श्रदासोकारेषु लाभश्रेषां जयश्रेषां कृतश्रेषां काका तेप्पिंచిన लोकावीरं श्रीरामं भूयो भूयो नमाम्यहं श्रीमहागणाधिपतये नमो नमः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा ओम माधन्याय केशवाय स्वाहा शनः विशिष्टायां श्रीमान श्रीमदाः ऋग्वेदस्य सुकालिकानिवदिस्य सुकालिकानि भक्तुनदिस्य लोकान् शरस्वयादम्बरोध्यामि लक्ष्मी गणपति नवदिस्य लक्ष्मी गणपति नवरात्रिनवदिस्य लोकजातस्मयादम्बरोध्यामि समासगोत्रनवदिस्य बाणदुर्गानवदिस्य भवानी नवदिस्य लिखितनायकनवदिस्य श्रीनायकनवदिस्य षडुम्बानाय गोत्रदिस्य रामनवदिस्य देवीनवदिस्य भवानीप्रसादस्य कृष्णप्रसादस्य लक्ष्मीनवदिस्य षडुम्बानां कृष्ण काका अमादगोत्रदिस्य श्यामनवदिस्य देवीनवदिस्य वंशीनवदिस्य अर्चनानवदिस्य बालाजीनवदिस्य तेजस्वीनवदिस्य राजवंशगोत्रदिस्य बन्नु चिमनवदिस्य बुक లో గోత్రాలు మూడు సైజునవదిस्य జ్యోతినవదిस्य కృష్ణనవదిस्य అర్థం ఉంటుంది శ్రీలంకనవదిस्य అయ్యగారిది ఉపేంద్రనవదిस्य ప్రవీణనవదిस्य ఇంకోటి పవిత్రనవదిस्य సభాసగోత్రనవదిस्य బాణవతి వెంకటేశ్వరనవదిस्य బాణనాగమనవదిस्य దుర్గానవదిस्य సిద్ధివినాయకనవదిस्य అర్థం ఉంటుంది దుర్గాప్రసాదనవదిस्य మీరే रजतगोत्रदिस्य बालकृष्णनवदिस्य वेङ्कटनवदिस्य श्रीनवदिस्य सञ्जयनवदिस्य ललितनवदिस्य दशरथनवदिस्य षडुम्बानां गोत्रदिस्य रामानुजनवदिस्य लोलितनवदिस्य राजगोपालनवदिस्य आषाढनवदिस्य कल्याणनवदिस्य सायसरलनवदिस्य शिवविश्रावद्दिरस्तु गोत्रदिस्य కొలిగిపూడి శ్రీనివాసనవదిस्य माधवनवदिस्य సాయి అక్షర सायक्षरनवदिस्य शिवविश्रावद्दिरस्तु उमादगोत्रदिस्य मूलदुर्गानवदिस्य ज्योतिनवदिस्य సత్య सत्यसागरनवदिस्य शिवानायकनवदिस्य लक्ष्मीनवदिस्य षडुम्बानां కొండూరు श्रीनिवासनवदिस्य జానీల గోత్రం गोत्रदिस्य కనకదుర్గ లోకేష్ लोकेशनवदिस्य హిమబిందు లౌహిత్ षडुम्बानां चप्पलि षडुम्बानां क्षेम धैर्य इभ्रिय अभय आयुरु आरोग्य ऐश्वर्य उद्धिरस्तु लक्ष्मी नमस्कार చేసుకోండి आयुदेवराणि दुरारं दर्शनीयदर्शनीयस्थायादम्बरोज्यमि जयादायनस्थान भवद्भवाय नमः तांबूलं तांबूలం नमस्कार చేసుకోండి तांबूलांतरं तांबूలం ఉపయోగించిన డబ్బులు గాతం విజ్ఞాయ गातम विज्ञायाय गातम विज्वदे देवीरस्त्रान्व्या भोज्जानस्तेः स्वेन स्थिरारेङ्गणे देवीरस्त्रान्व्या भोज्जानस्तेः लोकायर्ष्ण्यादर्शन्यादम्बरोज्याय क्लास गन्धरस बुड्विटम गातम विज्ञायाय गातम विज्वदे देवीरस्त्रान्व्या भोज्जानस्तेः लोकायर्ष्ण्यादम्बरस्थ कुंकुमबुड्विटे गातम विज्वदे देवीरस्त्रान्व्या भोज्जानस्तेः लोकायर्ष्ण्यादर्शन्यादम्बरोज्याय जयस्तान अंदर रक्षण वेसको गातम विज्ञायाय गातम विज्वदे देव पशु को करेंगे गातम विज्ञायाय गातम विज्वदे देवीरस्त्रान्व्याः ऊर्ध्वानस्ते लोकाविरस्नादस्तयादम्बरोज्याय जयादनस्तानराः स्वेरस्थिरारे गातम विज्वदे देवी अंदर आओपल बेंडी गातम विज्ञायाय गातम विज्वदे देवीरस्त्राः स्थिरान्व्याः ऊर्ध्वानस्ते
देवीरस्नाः स्थिराव्याः ऊर्ध्वानस्तीः लोकाश्यानस्तया नीलबेल्ली गातुं ज्वदे देवीरस्नाव्याः ऊर्ध्वानस्तीः लोकाश्यानस्तयात्मरज्ञा तोंबाग తీసుకొని మూడు సార్లు తిప్పమ్మ గాతुं ज्वदे देवीरस्नाव्याः దండని गातुं ज्वदे देवीरस्नाव्याः गातुं ज्वदे देवीरस्नाव्याः ऊर्ध्वानस्तीः लोकाश्यानस्तयात्मरस्तनाः गंगे जवनचे पावल कట్టला जोड़ कట్టना गातुं ज्वदे पట్టుకోండి ఒకటి गातुं ज्वदे देवीरस्नाः शेरस्निरारेंगल्दे देवीरस्नाव्याः ऊर्ध्वानस्तेलस्यात्मरज्ञा जय